श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्य विद्यान् वसुमृद्धान् अश्विनो मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्चाशक्यानि भारत इहैकस्थं जगत्कृष्णं पश्याद्य सचराचरम् मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव चक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोत्तरायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् अनुग्रहाय परमम् गुह्यमध्यात्मसंहितम् यत्त्वयोक्तं वदस्तेन मोहोऽयं विगतो मम भूतानां शुद्धो विस्तरशोभया तत्त्वज्ञानपत्राक्षं महात्म्यमपि श्राव्यम् एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमा मनसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे